इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः बलदेवानंद सागरः। अद्य केरल राज्ये एर्नाकुलम जनपदे अस्मिन् सुप्रसिद्धे मौट्टुपुरा स्थले एकः अद्भुतः कार्यक्रमः प्रकल्पितः। कार्यक्रमः आसीत् संस्कृतदिवसः। संस्कृतदिवसम् अभिलक्ष्य अत्र सनातन विद्यालयेन एकं बृहद् आयोजनं कृतं। सर्वेपि नगरवासिनः जनाः महिलाः अत्र समवेताः। पुण्यम् इदं स्थलं महादेवस्य अत्र प्रतिष्ठापनम्। अत्र भगवत्याः अन्तर्वाहिन्याः गंगायाः प्रवाहः परिदृश्यते। पौराणिकमिदं स्थलं काशीक्षेत्रमिति। अत्र केरलराज्यस्य काशीक्षेत्रम् इति कृत्वा अहमत्र आगतः। अतितराम् आनन्दसन्दोहम् अन्वभवम्। कार्यक्रमे अस्मिन् सरस्वती इति लघुबालिकया एका रुचिकरी कथा श्राविता। सर्वैरपि वक्तृभिः स्वस्वविचाराः प्रकटिताः। श्रोतृभिः अतितराम् उत्साहेन सहभागित्वम्। निर्व्यूढम् धैर्येण च सर्वे श्रुताः। कार्यक्रमः अयम् अतितराम् सफलः अजायतः। इति वार्ताः।